सर्गतः 40 सर्गपर्यन्तम् श्लोकपारायणम् अन्योन्यसाहाय्येन आचार्यमुखेन करिष्यामहे। श्रीरामप्रार्थना। रामाय रामभद्राय रामचन्द्राय वेधसे रघुनाथाय नाथाय सीतायाः पतये नमः। श्री आञ्जनेय प्रार्थना। गोष्पदीकृतवाराशिम् मशकीकृतराक्षसम् रामायण महामाला रत्नम् वन्दे नीलात्मजम्। श्रीवाल्मीकि प्रार्थना। कूजन्तम् राम रामेति मधुरम् मधुराक्षरम् आरुह्य कविताशाखाम् वन्दे वाल्मीकि कोकिलम्। श्रीहनुमते नमः। अथ श्रीमद् रामायणे आदिकाव्ये सुन्दरकाण्डे 38 सर्गः। रामभद्रमहेश्वास रघुवीरनृपोत्तमा भोदशास्यान्तकास्माकम् रक्षाम् देहि श्रियम् च ते। ततः स कपिशार्दूलः तेन वाक्येन हर्षितः सीतामुवाच तच्छ्रुत्वा वाक्यम् वाक्यविशारदः। ततः स कपिशार्दूलः तेन वाक्येन हर्षितः सीतामुवाच तच्छ्रुत्वा वाक्यम् वाक्यविशारदः। युक्तरूपम् त्वया देवी भाषितम् शुभदर्शने सदृशम् श्रीस्वभावस्य साध्वीनाम् विनयस्य च। स्त्रीत्वम् न तु समर्थम् हि सागरम् यतिवर्तितुम् मामधिष्ठाय विस्तीर्णम् शतयोजनमायतम्। द्वितीयम् कारणम् यच्च ब्रवीषि विनयान्विते रामादन्यस्य नार्हामि संस्पर्शमिति जानकी। एतत्ते देवि सदृशम् पत्न्यास्तस्य महात्मनः काह्यन्या त्वामृते देवी ब्रूयात् वचनमीदृशम्। श्रोष्यते चैव काकुत्स्थः सर्वम् निरवशेषतः। चेष्टितम् यत्त्वया देवी भाषितम् मम चाग्रतः कारणैर्बहुभिर्देवी रामप्रियचिकीर्षया। स्नेहप्रस्कन्नमनसा मयि तत्समुदीरितम् लङ्काया दुष्प्रवेशत्वात् दुस्तरत्वान्महोदधेः सामर्थ्यादात्मनश्चैव मयि तत्समुदीरितम्। इच्छामि त्वाम् समानेतुम् अद्यैव रघुबन्धुना गुरुस्नेहेन भक्त्या च नान्यथैतदुदाहृतम्। यदि नोत्सहसे जातुम् मया सार्धमनिन्दिते अभिज्ञानम् प्रयच्छत्वम् जानीयाद्राघवो हि तत्। एवमुक्ता हनुमता सीता सुरसुतोपमा उवाच वचनम् मन्दम् बाष्पप्रग्रथिताक्षरम्। इदम् श्रेष्ठमभिज्ञानम् ब्रूयास्त्वन्तु मम प्रियम्। शैलस्य चित्रकूटस्य पादे पूर्वोत्तरे पुरा तापसाश्रमवासिन्याः राज्यमूलफलोदके तस्मिन् सिद्धाश्रमे देशे मन्दाकिन्याह्यदूरतः। तस्योपवनषण्डेषु नानापुष्पसुगन्धिषु विहृत्य सलिलक्लिन्ना तवाङ्के समुपाविशम्। ततो माम् समायुक्तः वायसः पर्यतुण्डयत् तमहम् लोष्टमुद्यम्य वारयामि स्म वायसम्। दारयन् स च माम् काकः तत्रैव परिलीयते न चाप्युपानमन्मांसात् भक्षार्थी बलिभोजनः। उत्कर्षन्त्याम् च रशनाम् क्रुद्धायाम् मयि पक्षिणी स्रस्यमाने च वसने ततो दृष्ट्वा त्वया ह्यहम् त्वयापहसिता चाहम्
क्रुद्धा संलज्जिता तदा भक्षक्रुद्धेन काकेन दारिता त्वामुपागता आसीनस्य च ते श्रान्ता पुनरुत्सङ्गमाविशम् क्रुध्यन्ती च प्रहृष्टेन त्वयाहम् परिसान्विता बाष्पपूर्णमुखी मन्दम् चक्षुषी परिमार्जति लक्षिताहम् त्वया नाथ वायसेन प्रकोपिता परिश्रमात् प्रसुप्ता च राघवाङ्केऽप्यहम् चिरम् पर्यायेण प्रसुप्तश्च ममाङ्के भरताग्रजः स तत्र पुनरेवाथ वायसः समुपागमतो ततः सुप्तप्रबुद्धाम् माम् रामस्याङ्कात् समुत्थिताम् वायसः सहसागम्य विदधारस्तनान्तरे पुनः पुनरथोत्पत्य विदधारसमाम् भृशम् ततः समुक्षितो रामः मुक्तैः शोणितबिन्दुभिः वायसेन ततस्तेन बलवत्क्लिश्यमानया समया बोधितः श्रीमान् सुखसुप्तः परन्तपः समाम् दृष्ट्वा महाबाहुः वितुर्नाम् स्तनयोस्तदा आशीविष इव क्रुद्धः श्वसन् वाक्यमभाषत केन केनागनासोरु विक्षतम् वै स्तनान्तरम् कः क्रीडति सरोषेण पञ्चवक्त्रेण भोगिना वीक्षमाणस्ततस्तम् वै वायसम् समुदैक्षत नखैः सरुधिरैस्तीक्ष्णैः मामेवाभिमुखम् स्थितम् पुत्रः किल सशक्रस्य वायसः पतताम् वरः धरान्तरगतः शीघ्रम् पवनस्य गतौ समः ततस्तस्मिन्महाबाहुः कोपसंवर्तिते क्षणः वायसे कृतवान् क्रूराम् मतिम् मतिमताम् वरः सदर्भम् संस्तराद्गृह्य ब्राह्मेणास्त्रेण योजयत् सदीप्त इव कालाग्निः जज्वालाभिमुखोद्विजम् सतम् प्रदीप्तम् चिक्षेप दर्भन्तम् वायसम् प्रति ततस्तम् वायसन्दर्भः सोऽम्बरेणुजगामः अनुसृप्तस्तदा काकः जगाम विविधाम् गतिम् लोककाम इमम् लोकम् सर्वम् वै विचचारः सपित्रा च परित्यक्तः सुरैश्च समहर्षिभिः त्रीन् लोकान् सम्परिक्रम्य तमेव शरणम् गतः सतन्निपतितम् भूमौ शरण्यः शरणागतम् वदार्हमपि काकुत्स्थः कृपया पर्यपालयत् न शर्म लब्ध्वा लोकेषु तमेव शरणम् गतः परिज्ञूनम् विषण्णम् च सतमायान्तमब्रवीत् मोघम् कर्तुम् न शक्यन्तु ब्राह्ममस्तुम् तदुच्यताम् हिनस्तु दक्षिणाक्षित्वत् शर इत्यथसोऽब्रवीत् ततस्तस्याक्षिकाकस्य हिनस्ति स्म सदक्षिणम् दत्त्वा सदक्षिणम् नेत्रम् प्राणेभ्यः परिरक्षितः स रामाय नमस्कृत्वा राज्ञे दशरथाय च विसृष्टस्तेन वीरेण प्रतिपेदे स्वमालयम् मर्तृकेकाकमात्रे तु ब्रह्मास्त्रम् समुदीरितम् तस्माद्यो माम् हरत्तत्वः क्षमसेतम् महीपते सकुरुष्व महोत्साहः कृपाम् मयि नरर्षभ त्वया नाथवती नाथ अनाथा इव दृश्यते आनुशंस्यम् वरो धर्मः त्वत्त एव मया श्रुतः जानामि त्वाम् महावीर्यम् महोत्साहम् महाबलम् अपारपारमक्षोभ्यम् गाम्भीर्यात् सागरोपमम् भर्तारम् समुद्रायाः धरण्या वासवोपमम्
एवमस्त्रविदाम् श्रेष्ठः सत्यवान् बलवानपि किमर्थमस्त्रम् रक्षस्सु न योजयति राघवः न नागानापि गन्धर्वाः नासुरा न मरुद्गणाः रामस्य समरे वेगम् शक्ताः प्रतिसमाधितुम् तस्य वीर्यवतः कश्चित् यद्यस्ति मयि सम्भ्रमः किमर्थम् न शरैस्तीक्ष्णैः क्षयम् नयति राक्षसान् भ्रातुरादेशमादाय लक्ष्मणो वा परन्तपः कस्य हेतोर्न माम् वीरः परित्राति महाबलः यदि तौ पुरुषव्याघ्रौ वायुवग्निसमतेजसौ सुराणामपि दुर्धर्षौ किमर्थम् मामुपेक्षतः मयैव दुष्कृतम् किञ्चित् महदस्ति न संशयः समर्थावपि तौ यन्माम् नावेक्षेते परन्तपौ वैदेह्यावचनम् श्रुत्वा करुणम् साश्रुभाषितम् अथाब्रवीन्महातेजाः हनूमान् मारुतात्मजः त्वच्छोकविमुखो रामः देवि सत्येन मे शके रामे दुःखाभिपन्ने च लक्ष्मणः परितप्यते कथञ्चिद्भवति दृष्टा न कालः परिशोचितुम् इमम् मुहूर्तम् दुःखानाम् द्रक्ष्यस्यन्तमनिन्दिते तावुभौ पुरुषव्याघ्रौ राजपुत्रौ महाबलौ त्वद्दर्शनकृतोत्साहौ लङ्काम् भस्मीकरिष्यतः हत्वा च समरे क्रूरम् रावणम् सह बान्धवम् राघवस्त्वाम् विशालाक्षि नेष्यति स्वाम् पुरीम् प्रति ब्रूहि यद्राघवो वाच्यः लक्ष्मणश्च महाबलः सुग्रीवो वापि तेजस्वी हरयोऽपि समागताः इत्युक्तवति तस्मिंश्च सीता सुरसुतोपमा उवाच शोकसन्तप्ता हनूमङ्गमम् कौसल्यालोकभक्तारम् सुषुवेयम् मनस्विनी तम् ममार्थे सुखम् पृच्छ शिरसा चाभिवादय सजश्च सर्वरत्नानि प्रियायाश्च वराङ्गनाः ऐश्वर्यम् च विशालायाम् पृथिव्यामपि दुर्लभम् पितरम् मातरम् चैव सम्मान्याभिप्रसाद्य च अनुप्रव्रजितो रामम् सुमित्रायेन सुप्रजाः आनुकूल्येन धर्मात्मा त्यक्त्वा सुखमनुत्तमम् अनुगच्छति काकुत्स्थम् भ्रातरम् पालयन् वने सिंहस्कन्धो महाबाहुः मनस्वी प्रियदर्शनः पितृवद्वर्तते रामे मातुलन्माम् समाचरन् क्रियमाणाम् तदा वीरः न तु माम् वेद लक्ष्मणः वृद्धोपसेवी लक्ष्मीवान् शक्तो न बहुभाषिता राजपुत्रः प्रियश्रेष्ठः सदृशश्वशुरस्य मे मम प्रियतरो नित्यम् भ्राता रामस्य लक्ष्मणः नियुक्तो धुर्यस्याम् तु तामुद्वहति वीर्यवान् यम् दृष्ट्वा राघवो नैव वृत्तमार्यमनुस्मरेत् सममार्थाय कुशलम् वक्तव्यो वचनान् मम मृदुर्नित्यम् शुचिर्दक्षः प्रियो रामस्य लक्ष्मणः यथा हि वानरश्रेष्ठ दुःखक्षयकरो भवेत् त्वमस्मिन् कार्यनिर्योगे प्रमाणम् हरिसत्तमा राघवस्तत्समारम्भात् मयि यत्नपरो भवेत् इदम् ब्रूयाश्च मे नाथम् शूरम् रामम् पुनः पुनः जीवितम् धारयिष्यामि मासम् दशरथात्मजा ऊर्ध्वम् मासान्न जीवेयम् सत्येनाहम् ब्रवीमि ते रावणेनोपरुद्धाम् माम्
निकृत्या पापकर्मणा त्रातुमर्हसि वीरत्वम् पातालादिव कौशिकीम् ततो वस्त्रगतम् मुक्त्वा दिव्यम् चूडामणिम् शुभम् प्रदेयो राघवायेति सीता हनुमते ददौ प्रतिगृह्य ततो वीरः मणिरत्नमनुत्तमम् अङ्गुल्या योजयामास नह्यस्य प्राभवद्भुजः मणिरत्नम् कपिवरः प्रतिगृह्याभिवाद्य च सीताम् प्रदक्षिणम् कृत्वा प्रणतः पार्श्वतः स्थितः हर्षेण महता युक्तः सीतादर्शनजेन सह हृदयेन गतो रामम् शरीरेण तु विष्ठितः मणिवरमुपगृह्य तम् महार्हम् जनकनृपात्मजया धृतम् प्रभावात् गिरिनिव पवनावधूतमुक्तः सुखितमनाः प्रतिसङ्क्रमम् प्रपेदे मणिवरमुपगृह्य तम् महार्हम् जनकनृपात्मजया धृतम् प्रभावात् गिरिनिव पवनावधूतमुक्तः सुखितमनाः प्रतिसङ्क्रमम् प्रपेदे रामभद्रमहेश्वास रघुवीरनृपोत्तमा भोजशास्यान्तकास्माकम् रक्षाम् देहि श्रियन्त्य ते इत्यार्षे श्रीमद् रामायणे आदिकाव्ये सुन्दरकाण्डे 38 सर्गः अथ श्रीमद् रामायणे आदिकाव्ये सुन्दरकाण्डे 39 सर्गः रामभद्रमहेश्वास रघुवीरनृपोत्तमा भोजशास्यान्तकास्माकम् रक्षाम् देहि श्रियन्त्य ते मणिम् दत्त्वा ततः सीता हनुमन्तमथाब्रवीत् अभिज्ञानमभिज्ञातम् एतद्रामस्य तत्त्वतः मणिम् दत्त्वा ततः सीता हनुमन्तमथाब्रवीत् अभिज्ञानमभिज्ञातम् एतद्रामस्य तत्त्वतः मणिम् तु दृष्ट्वा रामो वै त्रयाणाम् संस्मयतो यत्नः दुःखक्षयकरो भवेत् सतथेति प्रतिज्ञाय मारुतिर्भीमविक्रमः शिरसावन्यवैदेहीम् गमनायोपचक्रमे ज्ञात्वा सम्प्रस्थितम् देवी वानरम् मारुतात्मजम् बाष्पगद्गदया वाचा मैथिलीवाक्यमब्रवीथ कुशलम् धर्मसंहितम् यथा स च महाबाहुः माम् तारयति राघवः अस्माद्दुःखाम्बुसंरोधात् त्वम् समाधातुमर्हसि।